सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रतोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीक्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामरवदाप्सरसां गणं च योऽन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवट्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रतोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीक्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या
विद्याधरामारवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवट्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रान् सौभाग्यसम्पदधिक्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेन भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दधा तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामारवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवट्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रान् सौभाग्यसम्पदधिक्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलभाणो
देवप्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदघोरगसिद्धसाध्या विद्याधरामरवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीप्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदघोरगसिद्धसाध्या विद्याधरामरवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये
परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीप्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विदातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामारवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अथ प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवट्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीप्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विदातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामारवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अथ प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवट्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः सत्यं ब्रवीमि परलोकहितं ब्रवीमि
सारं ब्रवीम्युपनिषद्धृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रतोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रान् सौभाग्यसम्पदधिक्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेन भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामारवदाप्सरसां गणं च योऽन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्धृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रतोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रान् सौभाग्यसम्पदधिक्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेन भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या
विद्याधरामरवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीप्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विदातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेन भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दधा तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामरवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीप्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विदातुमभिवाञ्छति शूलभाणो
देवप्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामारवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीक्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विदातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामारवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिषदृतयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सरोळयमीश्वर पदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोक्षे येनार्चितं शिवम् अभिप्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैः नभिवन्ति मूढाः तज्जन्मजन्मसु भवन्ति नरादरिद्राः ये वै प्रदोक्षसमये
परमेश्वरस्य कुर्वन्त्यनन्यमनसो हि सरोजपूजां नित्यं प्रविध्यन धान्यकळत्रपुत्रं सौभाग्यसम्पददीप्तास्त इहैहवलोके कैलासशैलभावेन त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यं विदातुमभिवाञ्छति शूलभाणो देवप्रदोषसमयेन भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमहो वेणुं दध तालो निद्रकरमा भगवती गेयप्रयोगाग्नि विष्णुसान्द्रमृदङ्गवदनपडुदेवः समानन्दान् सेवन्दतमनुप्रदोक्ष समये देवं मृढान् गन्धर्वयक्षपदगोरगसिद्धसाध्या विद्याधरामारवदाप्सरसां गणं च योऽन्यन्यत्रिलोकनिलयाः सह भूतवर्गः प्राप्ते प्रदोक्षसमये हरवार्षसंस्था अध प्रदोक्षे शिव एक एव पूज्यस्तनान्यहरिवत्मजाद्यः तस्मिन् महेशे विदितेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः।